హరి ఓం శ్రీమన్నారాయణేము నలభై ఒకటవ దశకము గోపికల ఆనంద హల బ్రజేశ్వరీశ్వరీ సమాజి భీతచేత సమాని భీతచేత निष्पिष्ट निःशेषतरुम् निरीक्ष्य निष्पिष्टनिःशेषतरुम् निरीक्ष्य कञ्चित् पदार्थम् शरणम् गतस्त्वाम् कञ्चित् पदार्थम् शरणम् गतस्त्वाम् व्रजेश्वरः सौरिवचो निसंज्ञा समाव्रजन्ननिभीतचेताः निष्पिष्टनिःशेषतरुम् निरीक्ष्य कञ्चित् पदात्थम् शरणम् गतस्वा निसम्यगोपी वचनादुदन्तम् निसम्यगोपी वचनादुदन्तम् सर्वेऽपि गोपा भयविस्मयान्धाः सर्वेऽपि गोपा भयविस्मयान्धा त्वत्पातितं घोरपिसा च देहम् त्वत्पातितं घोरपिसा देहम् देवोर्विदूरेथ कुठारकृतं देवोर्विदूरेथ कुठारकृतं निसं गोपी वचनादुरन्तम् सर्वेऽपि गोपाभयविस्मयान्ता

समुचलन्नुच्चतरो हि धूमः चलन्नुच्चतरो हि धूमः शङ्कामधादागरवः किम् चान्दनो गौल् चान्दनो धवेति त्वत्पीतपूतस्तनतच्छरीरात् समुचलन्नु च तरो हि धूमः किमेष किम् चान्दनो गौल्गुलवोऽथवेति मदङ्गसङ्गस्य फलं न दूरे मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावत् भवतामपि स्यात् क्षणेन तावत् भवतामपि स्यात् इत्युल्लपन् वल्लभतल्लजेभ्यस्त्वम् इत्युल्लपन् पोता न पोतनामातनुथाः सुगन्धिम् पूतनामातनुथा फलम् न दूरे क्षणेन तावद्भवतामपि स्यात् इत्युल्लभन् पुरनामातनुथाः सुगन्धिम् चित्रम् पिसाध्यानहतः कुमारः चित्रम् पिसाध्यानहतः कुमारः चित्रम् पुरैवा कथि सौरिणेदम् चित्रम् पुरैवा कथि सौरिणेदम् इति प्रशंसन् किल गोपलोको इति प्रशंसन् किल गोपलोको भवन् मुखालोकरसेनमाङ्क्षीत् भवन् मुखालोकरसे न हतः कुमारः चित्रम् पुरैवा कति सौरिभेदम् इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसेन्यमाङ्क्षीत् दिने दिनेऽथ प्रतिवृद्धलक्ष्मीः दिने दिनेथ प्रतिवृद्धलक्ष्मी अक्षीणमाङ्गल्यस्यतो व्रजोऽयम् क्षीण व्रजोऽयम् भवन्निवासादयि वासुदेवा भवन्निवासादय वासुदेवा प्रमोदसान्द्रः परितो विरेजे प्रमोदसान्द्रः परितो विरेजे दिने दिने दिनेथ प्रतिवृद्धलक्ष्मीः अक्षीण माङ्गल्य सतो व्रजोऽयम् भवन्निवासादयि वासुदेव प्रमोदसान्द्रः परितो विरेजे गृहेषु ते कोमलरूपहास गृहेषु ते कोमलरूपहास गृहेषु ते कोमलरूपः समिथः गृहेषु ते कोमलरूपः समितः कथा सङ्कुलिताः कमन्यः कथा वृत्तेषु कृत्येषु भवन्निरीक्षा वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यहमद्यनन्दन् समागताः प्रत्यहमद्यनन्दन् गृहेषु ते कोमलरूपः समितः कथा सङ्कुलिताः कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यहमद्यनन्दन् अहो कुमारो मयि दत्तदृष्टिः अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं माम् प्रतिवत्सकेन स्मितं कृतं माम् प्रतिवत्सकेन एहि मामित्युपसार्यपाणिम् एहि मामित्युपसार्यपाणिम् त्वयि स किम् किम् न कृतम् वधूभिः त्वयि स किम् न वधूभिः अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतम् माम् प्रतिवत्सयेन ये ये हि त्वयि स किम् न वधूभिः Бывает два поста. स्पर्शन कौतुन स्पर्शन कौतुन करात्कोपून करात् गोपवधन नीतस्व्र सरोजमाला नीतस्व्र सरोजमाला व्याल विलोल बतुलाम ी ज्ञानम् बिलोलम्बतुलामलासि भवद्वपुः स्पर्शनकौतुकेन कराकरम् गोपवधूजनेन नीतस्त्वमाताम्र सरोजमाला यालम् बिलोलम्बतुलामलासि निपाययन्ति स्तनमम् कगम् त्वाम् निपायन्ति स्तनमङ्गम् त्वां विलोकयन्ति वदनं हसन्ति विलोकयन्ति वदनं हसन्ति दशां यशोदा कथमाम् न भेजे दशां यशोदा कथमाम् स तादृशः రే గదాన్ మా సృశాయి హన్ మా నియంతి స్థలమంగ విలోకయంతి పదనం హసంతి దశాం యశోద కథ మాం న భేజే సతృశ పాన్ మా గోపికిల ఆనంద హేళాను ನಲಪದ ದಶಕ ಸಮಾಪ್ತ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಹರಿಮೋ